अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं। जघानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं। बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम्। एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यं अच्युतम् अनेक विचित्रवर्णावक्त्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम्। पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले। यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेवावशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं। नववारं पठेन्नित्यं राजभोगमवाप्नुयात्। दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेर्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं। जघानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं। बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम्। एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम्। पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले। यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्रा प्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमाप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीता प्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परम् येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जघानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम्। एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम्। पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मरकतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमाप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जघानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम्। एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुकतैरूपशोभिताङ्गम्। पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेवावशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं। नववारं पठे नित्यं राजभोगमवाप्नुयात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरम्। जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलम्। बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रम्। शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम्। पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः।